आदित्य हृदय स्तोत्रम इन प्रेज ऑफ लॉर्ड सन और आदित्य नारायण और सूर्य नारायण भानु भास्कर ऑल दीज आर द नेम्स ऑफ सन गॉड। आदित्य हृदयम इज कंपोज्ड बाय महर्षि वाल्मीकि एंड इट कम्स इन द एपिक ऑफ रामायण। It appears in Yuddha Kanda section of Ramayana. Now, this is a very commonly, recommended mantra or stotra in praise of Lord Sun. Especially when people are going through problems in their work or, problems in job or in finances or health problems, especially the heart ailments and blood pressure. So generally astrologers recommend this mantra, and this is very powerful mantra again. So actually the context here is Lord Shri Ram was fatigued after battling with so many warriors of Lanka, and he was really exasperated, but he was yet to fight and defeat the mighty demon king Ravana. And Ravana was very, very powerful. He even had lot of spiritual powers also. And to boost Lord Rama's confidence, sage Agastya recited Aditya Hridaya mantra, and he taught Rama the procedure of worshipping sun god or Surya Narayana, so that he could defeat his enemy in Ravana. So what are the benefits of chanting this stotra or listening to this stotra? You have to do it with faith. And if you want to chant, be very, very particular about every syllable you pronounce, because pronunciation is very, very important here. Otherwise, it will have ill effects. So, otherwise you can just listen to it, concentrate and listen to it. That's also good enough. So, if you chant this mantra or if you listen to this mantra with the proper concentration, it is bound to boost your self-confidence and help you to defeat in your enemies, and also help you in your career growth and to, enhance your career, enhance your finances, and also boost your health. That's the most important thing. So let me just recite this mantra for you now. Tatho yuddha parishrantam samare chintaya sthitam रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीद्रामो अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रु विनाशनं जयावहं जपेन्नित्यं अक्षय्यं परमं शुभं सर्वमंगलमांगल्यं सर्वपाप प्रणाशनं चिंताशोक प्रशमनं आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुर नमस्कृतं पूजयस्वं विवस्वन्तं भास्करं भुवनेश्वरं सर्वदेवात्मको हेशः तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदा कालो यमस्योमो हेपाम्पतिः पितरो वसवस्साध्य अश्विनौ मरुतो मनुः वायुर्वह्नि प्रजा प्राण ऋतुकर्ता प्रभाकरः आदित्या सविता सूर्यः हः पूषा गभस्तिमान् सुवर्णसदृशो भानु स्वर्णरेता दिवाकरः हरिदश्वसहस्रार्चि सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुस्त्वष्ट्वा मार्ताण्ड अंशुमान् हिरण्यगर्भस्तपनो शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदी ऋग्यजुसामपारगः
घनवृष्टिम् रपाम् मित्रो विन्ध्यवीति प्लवङ्गमः आतपी मण्डली मृत्युः पिङ्गळा सर्वतापनः कविर्विश्वो महातेज रक्तसर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशास्त्वं नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय सारंगाय नमो नमः नम पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वरक्षाय रौद्राय वपुषे नमः तमोग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमो विनिघ्नाय रवये लोकसाक्षिणे नाशयत्तेष वैभूतं तदेव सृजति प्रभुः पायत्तेष तपत्तेष वर्षत्तेष गवस्तिभिः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वाण्येषु रविप्रभुः एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिद्नावसीदति राघव पूजय स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं च वदिष्यति एवमुक्त्वा तथागस्तो जगाम च यथागतम् एतत् श्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रियतात्मवान् त्रिराचर्य शुचिर्भूत्वां धनुरादाय वीर्यवान् आदित्यं प्रेक्ष जप्त्वा तु परं हर्षमवाप्तवान् रावणं प्रेक्ष हृष्टात्मा युद्धाय समुपागतम् सर्वयत्नेन महतां वदे तस्य रतोऽभवत् अथ रविरवदन् निरीक्ष रामं मुदितमनाः परमं प्रहृष्यमाणः निशिचरपतिसंक्षयं विदित्वा सुरगणमद्य गतो वचस्वरेति इति श्री आदित्यहृदयस्तोत्रं सम्पूर्णं श्रीकृष्णार्पणमस्तु श्रीगुरुभ्यो नमः हरिः ओम्।